व्यङ्कटेशो वासुदेव प्रद्युम्नोमितविक्रम सङ्कर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दन पद्मनाभो व्यङ्कटाचलवासन सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सल गोविन्दो गोपति कृष्णकेशवो गरुडध्वज वराहो वामनश्चैव नारायण अधोक्षज श्रीधर पुण्डरीकाक्ष सर्वदेवस्तुतो हरि श्रीनृसिंहो महासिंह सूत्रकार पुरातन रमानाथो महीभर्ता मधुर पुरुषोत्तम चोडपुत्रप्रिय शान्तो ब्रह्मादीनां वरप्रद श्रीनिधि सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवास श्रियपतिः अच्युतानन्द गोविन्दो विष्णुर्वेङ्कटनायकः। सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणि। इतीदं कीर्तितं यस्य विष्णोरमिततेजसः त्रिकाले यः पठेन्नित्यं पापं तस्य न विद्यते। राजद्वारे पठेद्घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचन। अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत्। रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात्। यद्यदिष्टितमं लोके तत्तत् प्राप्नोत्य संशयः। ऐश्वर्यराजसम्मानं भक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्वैश्वर्यप्रदं नृणां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा व्यङ्कटमुत्तमं स्वामी पुष्करिणीतीरे रमया सह मोदते। कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः। वेङ्कटाद्रिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चन। वेङ्कटेशसमो देवो न भूतो न भविष्यति। इति ब्रह्माण्डपुराणे ब्रह्मनारदसंवादे श्रीवेङ्कटस्तोत्रं सम्पूर्णम्। श्रीसूक्तम्। हरि ओं हिरण्यवर्णां हरिणीं सुवर्णरजतस्त्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं कामश्वपुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवये शीर्मा देवी जुषतां कां सुस्मिता हिरण्यप्राकाराम् आर्द्रां ज्वलन्ती तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवये श्रियं चन्द्राप्रभासां यशसा ज्वलन्ती श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां ऋणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्थो वृक्षोऽथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाच्च बाह्या अलक्ष्मीः। उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे। क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वा निर्नुद मे गृहात्। गन्धद्वारां दुराधर्षां निष्टपुष्टां करीषिणीम् ईश्वरी सर्वभूतानां तामिहोपहवये श्रियं। मनसः काममाकुतिं वाचः सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः। कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपः स्रजन्तु स्निग्धानि चिक्लितवस मे गृहे नीचदेवीं मातरं श्रियं वासय मे कुले। आर्द्रा यः किरणीं यष्टिं सुवर्णां हेमालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दाशोऽश्वान् विन्देयं पुरुषानहम्। यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत्। फलश्रुति। पद्मानने पद्म उरु पद्माक्षि पद्मसम्भवे तन्मे भजसि पद्माक्षि येन सौख्यमलभाम्यहम्। अश्वदायै गोदायै धनदायै महाधने धनं मे लभतां देवी सर्वकामाञ्च देहि मे। पद्मानने पद्मविपद्मपत्रे पद्मप्रिये पद्मदलायताक्षि विश्वप्रिये विष्णुनोऽनुकूले त्वत्पादपद्ममयि सन्निधत्स्व। पुत्रं पौत्रं धनं धान्यं हस्त्यश्वादिगवेरथं प्रजानां भवसि माता आयुष्मन्तं करोतु मे। धनम् अग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनम् इन्द्रो बृहस्पतिर्वरुणं धनम् अस्तु मे। वैनतेय सोमं पिबं सोमं पिबतु वृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः। न क्रोधो न च मात्सर्यं न लोभो नाशुभा मतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत्। सरसीजनीलये सरोजहस्ते धवलतरांशुकगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यं। विष्णुपतिं क्षमां देवीं माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं देवी नामाम्यच्युतवल्लभां। महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। श्रीवर्चस्वम् आयुष्यम् आरोग्यमाविधाशोभमानं महीयते। धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः। इति श्रीसूक्तं। श्री महालक्ष्मी अष्टक। नमस्ते तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तु ते। नमस्ते गरुडारूढे कोलासुरभयङ्करी सर्वपापहरे देवी महालक्ष्मी नमोऽस्तु ते। सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तु ते। सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मी नमोऽस्तु ते। आद्यन्तरहिते देवी आद्यशक्ति महेश्वरी योगजे योगसम्भूते महालक्ष्मी नमोऽस्तु ते। स्थूलसूक्ष्ममहारौद्रे महाशक्ति महोदरे महापापहरे देवी महालक्ष्मी नमोऽस्तु ते। पद्मास्थं स्थिते देवी परब्रह्मस्वरूपिणी परमेशी जगन्मातर महालक्ष्मी नमोऽस्तु ते। श्वेतांबरधरे देवी नानालंकारभूषिते जगस्थिते जगन्मातर महालक्ष्मी नमोऽस्तु ते। महालक्ष्मी अष्टकस्तोत्रं यः पठेत् भक्तिमान् नरः सर्वसिद्धिं मवाप्नोति राज्यं प्राप्नोति सर्वदा। एककाले पठे नित्यं महापापविनाशनं द्विकालं यः पठे नित्यं धनधान्यसमन्वितः त्रिकालं यः पठे नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवे नित्यं प्रसन्ना वरदा शुभा। इति इंद्रकृत श्री महालक्ष्मी अष्टक स्तोत्र संपूर्णम्। श्री महालक्ष्मी माता की जय। शिव उवाच। शृणु देवी प्रवक्ष्यामि कुञ्जिकास्तोत्रमुत्तमम्। येन मन्त्रप्रभावेन चण्डीजाप शुभो भवेत्। न कवचं नार्गलास्तोत्रं कीलकं न रहस्यकं न सूक्तं नापि ध्यानं च न न्यासो न च वार्चनम्। कुञ्जिका पाठमात्रेण दुर्गा पाठफलं लभेत्। अतिगुह्यतरं देवी देवानामपि दुर्लभम्। गोपनीयं प्रयत्नेन स्वयोनिरिव पार्वती। मारणं मोहं वश्यं स्तम्भनोच्चाटनादिकं पाठमात्रेण सन्दिग्धे कुञ्जिकास्तोत्रमुत्तमम्। अथ मन्त्रः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ग्लौं हूं क्लीं जूं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल। ऐं ह्रीं क्लीं चामुण्डाय विच्चे ज्वल हं सं लं क्षं फट् स्वाहा। इति मन्त्रः। नमस्ते रुद्ररूपिण्ये नमस्ते मधुमर्दिनि नमः कैटभहारिण्ये नमस्ते महिषार्दिनि नमस्ते शुम्भहन्त्रे च निशुम्भासुरघातिनि। जाग्रतं हि महादेवी जपं सिद्धं कुरुष्व मे। ऐंकारी सृष्टिरूपायै ह्रींकारी प्रतिपालिका क्लींकारी क्रामरूपिण्ये बीजरूपे नमोऽस्तु ते। चामुण्डा चण्डघाती च ऐकारी वरदायिनी विच्चे चाभयदा नित्यं नमस्ते मन्त्ररूपिणी। धां धीं धूं दुर्जटे पत्नी वां वीं वूं वागधीश्वरी क्रां क्रीं क्लूं कालिका देवी शां शीं शूं मे शुभं कुरु। हुं हुं हुंकाररूपिण्ये जं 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 भानादिनी ब्रां ब्रीं ब्रूं भैरवी भद्रे भवान्यै ते नमो नमः। अं कं चं टं तं पं यं शं वीं दुं ऐं ह्रीं हं शं धिजाग्रं धिजाग्रं त्रोटय त्रोटय दीप्तं कुरु कुरु स्वाहा। पां पीं पुं पार्वती पूर्णा खां खीं खुं खेचरी तथा सां सीं सुं सप्तशती देव्या मन्त्रसिद्धिं कुरुष्व मे। कुञ्जिकायै नमो नमः। इदं तु कुञ्जिकास्तोत्रं मन्त्रजागर्ति हेतवे। अभक्तेनैव दातव्यं गोपितं रक्ष पार्वती। यस्तु कुञ्जिकया देवी हीना सप्तशतीं पठेत् न तस्य जायते सिद्धिर्जन्येरुदं न यथा। इति श्रीरुद्रामले गौरीतन्त्रे शिवपार्वती संवादे कुञ्जिकास्तोत्रं संपूर्णम्। श्री कनकधारा स्तोत्र मराठीमध्ये। उमलत्या कळांनी तमाल अलंकृत, जैसे भ्रमरी तेथे होते आश्रित। श्रीहरी रोमांच आभूषणांनी पुलकित, तेथे लक्ष्मी कटाक्ष लीला तद्वत नित्य वर्षत। मंगलाधिष्ठित लक्ष्मीची ती कटाक्ष लीला, तद्वतच राहो मजवरी नित्य मंगला। गुंजारव विकसित कमलावरी भ्रमराचे, क्षीरकन्या अवलोकित मुखकमल मुरारीचे। असावा तोची कटाक्ष लज्जायुक्त, प्राप्त होण्या मज धनवैभव नित्य। श्रीहरी देई शोभा सामर्थ्य देवाधिपतीस, लक्ष्मी देई आनंद त्या मुररिपू श्री हरीस। त्याच अत्यानंदी नयन कटाक्षाने, तू क्षणिक पहावे मजकडे कृपा दृष्टीने। आनंद कंद मुकुंद निद्रिस्त शेषावर, अनिमेष लक्ष्मी लुब्ध त्या सौंदर्यावर। तेच आनंद विभोर अर्धोन्मिलित नयन, करोत मला ऐश्वर्य संपन्न। मधु दैत्याचा वध करी तो नील कौस्तुभ विभूषित श्रीहरी। वक्षी शोभतसे इंद्रनीलमयी हारावली, हृदयी त्या निर्मिते प्रेम कमल निवासिनी। त्याच कमल निवासिनीची कटाक्ष मला सदोदित कल्याणकारी असावी मजला। तेज पुंज घन नील कैटभारी वक्षी विराजे, श्री लक्ष्मी विद्युल्ते परी तेथेची साजे। भार्गव कन्या विश्वमाता परम पूजनीय मूर्ती, करो सदोदित माझ्या कल्याणाची पूर्ती। सागर कन्या लक्ष्मीचा मंदालस, अर्धोन्मिलित दृष्टी प्रभाव आहेच खास। मधुमर्दनकारी श्रीहरी मंगल्याधिष्ट, त्या हृदयी प्रथमच मदन समाविष्ट। त्या लक्ष्मीचीच मृदु सौम्य दृष्टी, करो मजवर हमेशा दयाद्र कृपा वृष्टी। हे लक्ष्मी हरिप्रणयिनी तुझी दया, असे अनुकूल पवन रूपी माया। मायेने कर हा दुष्कर्मी उन्हाळा दूर, त्यात दरिद्र याने विषाद ग्रस्ताची भर। कृपेसाठी आर्त मी चातक शिशु सहान, तू मेघ वर्षावे धनरूपी जलधारा समान। तुझी दयाद्र दृष्टी देण्या स्वर्गपद समक्ष, असो इष्ट भक्त कोणी मंद वा अकार्यक्षम। तुझी कृपा दृष्टी कमळांतर्गत कोमलते समान, हे पद्मासना देवी आता करी समृद्धी महान। महालक्ष्मी तू वाग्देवता सृष्टी उत्पन्न काळी, तूच वैष्णवी शक्ती पालन क्रीडेचे वेळी। तू पत्नी सुंदर गरुडध्वज भगवान विष्णूंची, शाकंभरी प्रलय काळी चंद्रशेखर शंकराची। त्रिभुवन गुरु भगवान नारायण, त्यांच्या समवेतच तू विराजमान। त्यांच्या नित्य यौवना कोमलांगी प्रेमिकेला, नमस्कार माझा त्या श्रीलक्ष्मीला। नमस्कार त्या लक्ष्मीस रमणीय एकूण महासागरास, जी देते शुभ कर्माचे फल उत्तम। वेद विद्या स्वरूप अशी ती सर्वोत्तम, नमस्कार रती रूप स्थित शुद्ध प्रेमानंद मातेस। कमल सदनात असे जिचा नित्य निवास, नमस्कार नानाविधी शक्ती रूप अधिष्ठित मातेस। पुरुषोत्तमाच्या प्राणप्रिय पत्नीस, नमस्कार सर्व समृद्धी स्वरूप विद्यमान मातेस। कमलकांती आरक्त वर्ण मुखप्रभा लक्ष्मीस, नमस्कार क्षीरसागर संभूता सोमसुधा भगिनीस। नमस्कार नारायणाच्या प्रिय अर्धांगिनीस। पूज्य कमलाक्षी वंदने तुझ्या चरणीची, नांदीच साम्राज्य संपत्ती इंद्रियानंदाची। जडो छंद वंदनाचा तुझे मंगल चरण, मिळेल मोक्ष वैभव होते पाप हरण। लाभे कृपा कटाक्ष विधिपूर्वक उपासनेला, प्रसन्नता तुझी देते पूर्णत्व मनोरथाला। त्या श्री हरी हृदयेश्वरीचे गुण मी गातो, श्री लक्ष्मीला मी अनन्यतेने भजतो। कमल निवासिनी हरिप्रिय कांते, धवल वस्त्र गंधमाला तुला शोभते। हे देवी लक्ष्मी कमलधारिणी सौंदर्यवती, वैभव प्रदायिनी प्रसन्न हो मजवर्ती। जल निर्मळ स्वर्ग गंगेचे स्वर्ण कलशात धरुणी, दिग्गज करीती अभिषेक तुझवरती नित्य दिनी। सागर कन्याजी विश्वाधिपती श्री हरीची गृहिणी, तिला प्रातः काळी मी वंदितो प्रतिदिनी। देवी श्री लक्ष्मी पुंडरीक नयना श्री हरीची प्रियकांता, तू महापूर करुणेचा मी अग्रगण्य दरिद्री आता। मी गरीब तुझ्या दयेला योग्य आहे, तू मजकडे आता कृपा दृष्टीने पाहे। जे नित्य पठिती हे स्तोत्र भगवती श्री लक्ष्मीचे, वेदत्रयी स्वरूपा त्रिभुवन माता वाढवी ऐश्वर्य तयांचे। पावती श्रेष्ठता सद्गुणे होती भाग्यवान, विद्वानांतही मिळलं त्यांना मोठा मान।